त्रिदण्डहस्तं सितयज्ञसूत्रं काषायवस्त्रं लसदूर्ध्वपुण्ड्रं रथाङ्गशङ्खाङ्कितबाहुमूलं रामानुजार्यं शरणं प्रपद्ये। काषायं यज्ञसूत्रं शुचिवपुषि तथा चोर्ध्वपुण्ड्रं च भाले यस्यास्ते दक्षहस्ते कलिकुमतिगिरीदेन्द्रवज्रं त्रिदण्डं संसाराग्निप्रशान्ते भृतजलममलं दारुपात्रं पवित्रं श्रीविश्वक्सेनसूरे पदकमलयुगं श्रेयसे संश्रयामि। काषायशोभिकमणिवरं त्रिदण्डं सेनेशयोगिपदपङ्कजभृङ्गराजं वैकुण्ठनाथचरणाम्बुजशक्तिचित्तं लक्ष्मीप्रपन्नयतिवरमहं प्रपद्ये। सिद्धाश्रमे चरितनामवने विचित्रं गङ्गातटे प्रतिथ दिव्यसमाधिपीठं लक्ष्मीप्रपन्नपदपङ्कजशक्तिचित्तं वन्दे गुरुं प्रवरनाथमुदा अयोध्याम्। नित्यं देवमहर्षिवन्दितपदं गङ्गासुरं मे तटे विश्वक्सेनसुसिज्यपूजितपदं दिव्यैर्मुखैर्भूषितं श्रीरामानुजवादिभिः करवरैः लक्ष्मीप्रपन्नार्चितं वन्दे वामनकौशिकाश्रमपदं भक्तेष्टसिद्धिप्रदम्। तीर्थे वामनपादपद्मयुगले देवादिसेवारतं विश्वक्सेनयतीन्द्रमौलिकृपया भक्तिक्रियाभूषितं श्रीमज्जीयरदेशिक्रान्तियुगले ज्ञानक्रियाभास्वरं वन्दे भक्तिमयं गुणादिनिरतं पूज्यं गुरुं श्रीधरम्। काश्यां लक्ष्मीनृसिंहख्यातसुमठे प्रह्लादगङ्गातटे विश्वक्सेनयतीन्द्रमौलिकृपया श्रीकान्तसेवारतं श्रीमज्जीयरदेशिक्रान्तियुगले ज्ञानक्रियाभास्वरं वन्दे भक्तिमयं गुणादिनिरतं श्रीमुक्तिनाथं गुरुं। रामामाधवपादपद्मयुगले गङ्गाप्रयागस्थिते विश्वक्सेनयतीन्द्रमौलिकृपया भक्तिश्रियाभूषितं श्रीमज्जीयरदेशिक्रान्तियुगले कारुण्यसद्भाजनं नित्यं विष्णुपदारविन्दमुदितं श्रीरङ्गनाथं भजे। श्रीमाया मधुसूदनाद्रियुगले मायेति पुर्यां स्थिते विश्वक्सेनयतीन्द्रमौलिकृपया लब्धेकसञ्जीवनं श्रीमज्जीयरदेशिक्रान्तियुगले
श्रीहरिदेशिक्रान्तियुगले भक्त्यादिभावाश्रितं वन्दे वन्दविभाकरं मुनिवरं वैकुण्ठनाथं गुरुम् विश्वक्सेनयतीश्वरस्य कृपया लब्ध्वा त्रिदण्डं वरं तत्पदाम्बुजयो समर्थितमहो नैजं शुभं जीवनं श्रीवाग्यभूषण दिव्यभावनिपुणं श्रीकान्तभक्त्यारतं श्रीमध्वादिभयङ्करं यतिवरं नारायणं संश्रये विना वेङ्कटेशं ननाथो ननाथं सदा वेङ्कटेशं स्मरामि स्मरामि हरे वेङ्कटेश प्रसीद प्रसीद प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ अहं दूरतास्ते पदाम्भोजयुग्मा प्रणामीक्षयागत्य सेवां करोमि सकृत्सेवया नित्य सेवाफलं त्वं प्रयच्छ प्रयच्छ प्रभो वेङ्कटेश